इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्य वार्ताः। सर्वोच्च न्यायालयेन अद्य दिल्ली राज्यस्य मुख्यमन्त्रिणे आम आदमी पार्टीति दलस्य राष्ट्रिय संयोजकाय अरविन्द केजरीवालाय केन्द्रीय अन्वेषण विभाग द्वारा अभिलिखितायां कथितोत्पाद नीति अनियमिततायां पंजीकृते भ्रष्टाचार प्रकरणे प्रतिभूति प्रदत्ता। प्रशासनेन अण्डमान निकोबार द्वीप समूहस्थस्य पोर्ट ब्लेयर इत्यस्य नामांतरणं कृत्वा श्री विजयपुरम इति स्थापनस्य निर्णयो गृहीतः। हरियाणायाम् एकस्मिन्नेव चरणे सम्पाद्यमानेभ्यः निर्वाचनेभ्यः जम्मू कश्मीरे च तृतीय चरणीय मतदानेभ्यः नामांकनपत्राणां निरीक्षणकार्यं सम्पन्नम्। भारतीय खाद्य सुरक्षा गुणवत्ता अभिकरणेन सर्वेपि प्रदेशाः केन्द्रशासित प्रदेशाश्च निर्दिष्टाः सन्ति यत् व्रतोत्सवीय कालेऽस्मिन् खाद्य पदार्थेषु कथमपि अनुचित मिश्रणादिकं न भवेदिति। अपि च अमेरिकायाः राष्ट्रपतिः जो बाइडेनः अस्य मासस्य एकविंशे दिनांके क्वाड नेतृणां शिखर सम्मेलनस्य आतिथ्यं विदधास्यति। अथ वार्ताः विस्तरेण। सर्वोच्च न्यायालयेन अद्य दिल्ली राज्यस्य मुख्यमन्त्रिणे आम आदमी पार्टीति दलस्य राष्ट्रिय संयोजकाय अरविन्द केजरीवालाय केन्द्रीय अन्वेषण विभाग द्वारा अभिलिखितायां कथितोत्पाद नीति अनियमिततायां पंजीकृते भ्रष्टाचार प्रकरणे प्रतिभूति प्रदत्ता। मुख्यमन्त्रिणे केजरीवाल इत्यस्मै 10 लक्ष रूप्यकाणां प्रतिभूबन्धपत्रस्य आधारेण आश्वस्ति प्रदत्ता। सर्वोच्च न्यायालयेन तस्य प्रतिभूमुक्तेः विषये अपि समयाः स्थापिताः येन आपेति दलनेता प्रकरणस्य योग्यतायाः विषये वा किमपि सार्वजनिकं भाषणं कर्तुं नार्हति तथा च यावत् मुक्तः न भवति तावत् सः निम्न न्यायालयस्य पुरतः उपस्थितः भवेदिति। न्यायाधीशः सूर्यकान्तः अथ न्यायाधीशः उज्ज्वल भुइयां इत्येतयोः द्विसदस्यीय पीठेन दिल्ली राज्यस्य मुख्यमन्त्रिणे निर्णयोऽयं प्रदत्तः। श्री केजरीवालः अस्य वर्षस्य मार्च मासस्य एकविंशे दिनांके प्रवर्तन निदेशालयेन उत्पाद शुल्क नीत्या सम्बद्धे धनशोधन प्रकरणे निगडितः आसीत्। भारतीय जनता पार्टीति दलेन अद्य उक्तं यत् सर्वोच्च न्यायालयेन दिल्ल्याः मुख्यमन्त्रिणे अरविन्द केजरीवालाय दर्पणं दर्शितम् यतोहि मद्यनीति प्रकरणे तस्मै ससमयं प्रतिभूतिः प्रदत्तास्ति। नवदिल्ल्यां वार्ताहरैः सह भाषमाणः भाजपेति दल प्रवक्ता गौरव भाटियाः उक्तवान् यत् श्री केजरीवालस्य पक्षमासीत् यत् तस्य निगडनं विधिसम्मतं नास्तीति परं सर्वोच्च न्यायालयेन तस्य पक्षं निरसितमिति। तेनोक्तं यत् श्री केजरीवालाय न कदापि न हि केनापि न्यायालयेन आश्वस्तिः दत्ता न हि आरोपाश्च निरसिताः। अपरत्र आपेति दलस्य वरिष्ठ नेत्रा मनीष सिसोदिया इत्यनेन उक्तं यत् प्रतिभूति सिद्धयति यत् केन्द्रीयान्वेषणाभिकरणस्य प्रकरणं प्रवर्तन निदेशालयस्य प्रकरणात् मोचनावरोधाय एव आसीदिति। प्रशासनेन अण्डमान निकोबार द्वीप समूहस्थस्य पोर्ट ब्लेयर इत्यस्य नामांतरणं कृत्वा श्री विजयपुरम इति स्थापनस्य निर्णयो गृहीतोऽस्ति। एतस्य घोषणा केन्द्रीय गृहमन्त्रिणा श्री अमितशाहेन सामाजिक प्रसार तन्त्र जालीय सन्देशे कृता। हरियाणायाम् एकस्मिन्नेव चरणे सम्पाद्यमानेभ्यः निर्वाचनेभ्यः जम्मू कश्मीरे च तृतीय चरणीय मतदानेभ्यः नामांकनपत्राणां निरीक्षणकार्यं ह्यः सम्पन्नम्। हरियाणायाम् नामांकन प्रत्यावर्तनम् अस्य मासस्य 16 दिनांकं यावत् कर्तुं शक्यते। जम्मू कश्मीरे च 17 दिनांकं यावत् प्रत्याशिनः नामांकन प्रत्यावर्तनं कर्तुं शक्ष्यन्तीति निर्वाचनायोगस्य अस्ति घोषणा। भारतीय खाद्य सुरक्षा गुणवत्ता अभिकरणेन सर्वेपि प्रदेशाः केन्द्रशासित प्रदेशाश्च निर्दिष्टाः सन्ति यत् व्रतोत्सवीय कालेऽस्मिन् खाद्य पदार्थेषु कथमपि अनुचित मिश्रणादिकं न भवेदिति।
सहैव हि नियमिततया द्रुतक्रमेण च निरीक्षणादिकं कार्यं भवेदिति दिङ्निर्देशाः अभिकरणेन सन्ति निस्सारिताः। संस्कृत वार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। ग्रेटर नोएडा नगरस्य इंडिया एक्सपो सेंटर एंड मार्ट इत्यत्र आयोजिते सेमिकॉन इंडिया 2024 इत्यस्य अद्य अन्तिमः दिवसः अस्ति। त्रिदिवसीयः कार्यक्रमः बुधवासरे प्रधानमन्त्रिणा नरेन्द्र मोदिना उद्घाटितः। आकाशवाणी वार्तया सह वार्तालापं कुर्वन् सेमी इत्यस्य महानिदेशकः अजीत मनोचा अवदत् यत् सेमिकॉन इंडिया 2024 कस्यापि देशे आयोजितेषु सर्वाधिकं सफलेषु बृहत्तमेषु सेमिकॉन नगरेषु अन्यतमम् अस्तीति। सः अवदत् यत् सेमीकंडक्टर पारिस्थितिक तंत्र इत्यस्य शताधिकाः महानिदेशकाः अत्र भागं गृहीतवन्तः। कोहियंग टेक्नोलॉजी सिंगापुर इत्यस्य थॉमस लाउ इत्येषः अवदत् यत् सेमिकॉन इंडिया इति कार्यक्रमः तेषां कृते लाभप्रदः अस्ति, यतोहि अत्र भूरिशः उपस्थित्या सह अनेके सहयोगाः च अभवन्। ACES इत्यस्य विक्रांत गुप्तः अवदत् यत् पूर्वं सेमीकंडक्टर इत्यस्य उत्पादनं केवलं केषुचित् देशेषु एव सीमितम् आसीत्। उद्योग विशेषाः च तेषु आश्रिताः आसन्। परन्तु अधुना सेमिकॉन इंडिया इत्यादिभिः कार्यक्रमैः नूतनं पारिस्थितिकतन्त्रस्य विकासः भवन्नस्ति, येन अस्मै क्षेत्राय लाभप्रदं भविष्यति। केन्द्रीय गृहमन्त्री अमितशाहः श्वः नवदिल्ल्यां राजभाषा हीरक जयन्ती समारोहेण सह चतुर्थ अखिल भारतीय राजभाषा सम्मेलनस्य उद्घाटन सत्रमपि सम्बोधयिष्यति। राजभाषा विभागः हिन्दी भाषायाः राजभाषात्वेन 75 वर्षाणां पूर्तावधौ आयोजनमिदं समायोजयति। श्वः हिन्दी दिवसावसरे श्रीशाहः राजभाषा भारती इत्याख्यायाः पत्रिकायाः विशिष्टं हीरक जयन्त्यंकमपि लोकार्पयिष्यति। सहैव हि श्रीशाहः राजभाषा गौरव अथ राजभाषा कीर्ति इत्येतौ पुरस्कारौ अपि प्रदास्यति। NIA इति राष्ट्रियान्वेषणाभिकरणेन अद्य अनेकेषु स्थलेषु अन्वेषणाभियानं प्रचालितम्। भारतीय उच्चायोगस्योपरि आक्रमणमभिलक्ष्य कृतान्वेषणे पंजाबप्रान्तस्य नैकेषु स्थलेषु आकस्मिकान्वेषणकार्यं कृतम्। कनाडायां खालिस्तान समर्थकैः आक्षेपितान् आरोपाननुसारं आयोगेन अन्वेषणकार्यं कृतम्। अन्वेषणकार्याणि मुख्यतः मोगा गुरदासपुर अमृतसर जालंधर जनपदेषु विहितानि। अभिकरणानेन गतवर्षं ओटावायाः भारतीय दूतावासात् बहिः खालिस्तानिभिः कृतविरोधं विरुध्य प्रकरणमिदं पञ्जीकृतमासीत्। रक्षामन्त्रिणा राजनाथ सिंहेन ह्यः BLS-RSA इत्यस्य सफलपरीक्षणाय रक्षाशोधविकाससंघस्य भारतीय नौसेनायाः अन्येषां च हितधारकाणां प्रशंसा कृता। भारतीय ऋतुविज्ञान विभागेन आगामिषु कतिपयेषु दिनेषु उत्तराखण्ड उत्तरप्रदेश दिल्ली मध्यप्रदेश राजस्थान इत्येतेषु प्रदेशेषु प्रचण्ड वृष्टिः भविष्यतीति पूर्वसूचना दत्तास्ति। मध्यभारतस्य उपरि विकसितस्य अवसादस्य परिणामतया वृष्टिः अपेक्षिता अस्ति। उत्तराखण्डराज्ये ऋतुविज्ञान विभागेन 7 मण्डलेषु प्रचण्ड वृष्टि रेड अलर्ट इति रक्तिमा संचेतना, राज्यस्य शेषभागेषु काषायी संचेतना च प्रकाशिता अस्ति। अमेरिकायाः राष्ट्रपतिः जो बाइडेनः अस्य मासस्य 21 दिनांके क्वाड नेतृणां शिखर सम्मेलनस्य आतिथ्यं विदधास्यति। श्रीनरेन्द्रमोदिना सह अन्येऽपि नेतारः तत्र आहूताः भविष्यन्तीति व्हाइट हाउस इत्यस्य वार्ता सचिवेन केरिन जिन पीरे इत्यनया उक्तम् इति वार्ताः।